ನಮಃ. ಓಕೆ, ನಾವು ಎಲ್ಲಿದ್ದೇವೆ? ಓಂ ನಾರಾಯಣ. ತೇ ಅಸುರ, ಹೌದು. ಅಂದರೆ ದೇವಾಹ ವಾಚಂ ವಾಗಭಿಮಾನಿನಿ ದೇವತಾಂ ಪ್ರಾರ್ಥಿತವಂತಹ ಅಸ್ಮಭ್ಯಂ ಗಾಯ ಇತಿ ಉದ್ಗಾಯ ಇತಿ. ವಾಕ್ಚ ಅಗಾಯತ್, ಕಿಂತು ಅಥ ಕಥಮ್ ಅಗಾಯತ್? ವಾಚಿ ಗಾನಂ ನಿಸ್ವಾರ್ಥಂ ನಾಸೀತ್, ಸ ಏವ ದೋಷಃ. ತತ್ ಕಿಮುಚ್ಯತೆ? ದಟ್ ಭಾಷ್ಯೆ ಉಕ್ತಂ ಪವಮಾನಸೂತ್ರಂ ಕಿಂತ ಅನ್ಯತ್ ತತ್ತು ಮಯಾ ದ್ರಷ್ಟವ್ಯಂ ತತ್ತು ಕರ್ಮಕಾಂಡವಿಷಯಃ ತತ್ತು ದೃಷ್ಟಾಂತಃ ಉಕ್ತಃ. ಕಿಂತು ತತ್ರ ಪ್ರಸಂಗೆ ತತ್ ಅವಿಜ್ಞಾಯಾಪಿ ಅವಗಂತುಂ ಶಕ್ಯತೆ ತಾತ್ಪರ್ಯಂ. ಅವಿಜ್ಞಾಯಾಪಿ ತಥಾಪಿ ಅಹಂ ಪಠಿತ್ವಾ ಆನಂದಗಿರಿ ಟೀಕಾಂ ವಾ ಪಠಿತ್ವಾ श्वो वक्ष्यामि. अद्यैव वक्तव्यमासीत् नोक्तं मया. अत एव यत्तु गानसमये भोगः इत्युक्ते पवमानत्रयं देवेभ्यः अगायत्, किन्तु अवशिष्टशस्त्रं, शस्त्रं वा अस्त्रं वा, यत् कल्याणतमम् इत्युक्ते वागादिनिमित्तनिर्वृतो भोगः पवमानेषु अवशिष्टेषु नवसु स्तोत्रेषु. ಈ ಪವಮಾನಂ ಕಿಂ ಸ್ತೋತ್ರಂ ಕಿಂ ಇತಿ ಕರ್ಮಕಾಂಡಜ್ಞಾನಂ ಕಿಂಚಿತ್ ಅಪೇಕ್ಷಿತಂ. ತದೇವ ಮಯಾ ದ್ರಷ್ಟವ್ಯಂ ವಿಸ್ಮೃತಂ ಮಯಾ ಶ್ರೀಚರಣೈರಪಿ ವಿಸ್ತರೇಣ ನೋಕ್ತಂ ಅಲ್ಲವೇ? ಅತ ಏವ ಆನಂದಗಿರಿ ಟೀಕಾಂ ವಾ ಅಥವಾ ಅನ್ಯತ್ರ ವಾ ದೃಷ್ಟ್ವಾ ವಕ್ಷ್ಯಾಮಿ. ಕಿಂತು ಕಿಮಪಿ ಗಾನೇ ಅಂಶತಃ ದೇವಾರ್ಥಂ ದೇವಾನಾಂ ಕೃತೆ ಅಗಾಯತ್. उत्तम विषयः साधुभूतः आत्मार्थे अगायत्. सामान्यभोगः देवानां कृते अगायतिति एतावत् स्वार्थप्रयत्नम् अकार्षीदिति मात्रं तु ज्ञायते. तद्दृष्ट्वा किमभूत्? मन्त्रं पठामि. तद्दृष्ट्वा ते विदुः अनेनैव अनेन वै न उद्गात्रा अत्येष्यन्ति इति. सो ते भाष्यं पठामि. ओके, तत्र ततः एव अल्लिन्दलेन अतस्तदेव विशेष्यते यत् कल्याणं वदति इति. यत्तु वदनकार्यं सर्वसंघातोपकारात्मकं तद् यजमानमेव. सर्वसंघात उपकारात्मकं तद् याजमानमेव. सर्वसंघात उपकारात्मकं तत्र यजमानम् इत्युक्ते यजमानशरीरे यजमानार्थमेव. ಅಂದರೆ यो यज्ञं करोति स यजमानः. तस्य यजमानस्य शरीरे देवाः सन्ति. यजमानस्य शरीरे विविध इन्द्रियाणि सन्ति. तत्तत् इन्द्रिय अधिष्ठानदेवाः अपि सन्ति. तत्र एकस्मिन् यजमानदेहे एतत् प्रवर्तते इत्युच्यते. तत्र कल्याणवदन आत्मसम्बन्ध असङ्गावसरं. तत्र कल्याणवदन आत्मसम्बन्ध आसङ्गावसरं तत्र कल्याणवदनेन कल्याणवदनं कथम्? आत्मसम्बन्धं. यत्ते कल्याणं तदात्मने इति मन्त्रे उक्तं. यत् कल्याणम् उद्गानमासीत्, शोभनम् उद्गानमासीत्, तदात्मार्थम् अकार्षीत्. तदेव अस्मिन् वाक्ये उच्यते. तत्र कल्याणवदन आत्मसम्बन्ध आसङ्गः. आत्मसम्बन्धत्वात् आसङ्गो अस्ति. आत्मसम्बन्धार्थं कृतत्वात् आसङ्गः इत्युक्ते आसक्तिः. सो यत् कल्याणवदन आत्मसम्बन्ध आसङ्ग तदवसरं प्राप्य देवतायां रन्ध्रं प्रतिलभ्य आसङ्गावसरम्. अवसरम् इत्युक्ते चान्स्. सो तद् आसङ्गावसरं तद् आसक्ति अवसरं देवतायाः रन्ध्रम् इत्युक्ते दोषः.
तद्देवतायाः रन्ध्रं प्रतिलभ्य के देवाः देवाः अपश्यन् रन्ध्रं ते विदुः ते असुराः ते विदुः के असुराः कथं किं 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 किमुच्यते किं विदुः अनेन उद्गात्र अनेन अनेन इत्युक्ते उद्गात्र नो न इति पदमस्ति न इत्यस्य नः अस्मान् इति अस्मान् स्वाभाविकं ज्ञानं कर्म च अभिभूय अस्मान् अभिभूय अस्मान् इत्युक्ते असुरान् अभिभूय असुरान् अभिभूय इत्युक्ते असुराः कुत्र वर्तन्ते स्वाभाविक ज्ञानकर्मसु वर्तन्ते स्वाभाविक ज्ञानं स्वाभाविक कर्म रागद्वेषादिरूपं स्वाभाविक ज्ञानं स्वाभाविक कर्म सो अस्मान् इत्युक्ते को अर्थः स्वाभाविकं ज्ञानं कर्म च अभिभूय अतीत्य अस्मान् मंत्रः मंत्रः एकत्र भाष्यम् अन्यत्र तथा पठितुमपि न शक्यते ते उद्गात्र अत्येष्यन्ति अति एष्यन्ति इति वक्तव्यम् अति इति शब्देन अतीत्य अभिभूय अभिभूय एष्यन्ति इति शास्त्रजनितकर्मज्ञानरूपेण अतीत्य इति को अर्थः शास्त्रजनितकर्मज्ञानरूपेण ज्योतिषा उद्गात्रात्मना अत्येष्यन्ति शास्त्रजनितकर्म शास्त्रजनितज्ञानम् एतत्तु ज्योतिषं ज्योतिर्भवति ज्योतिरित्युक्ते आत्मनि ज्ञानं प्रकाशः तत् ज्योतिषा उद्गात्रात्मा तत् प्रकाशरूपः उद्गाता सो उद्गाता शास्त्रोक्त कर्म शास्त्रोक्त ज्ञानं प्राप्य शास्त्रोक्त कर्मणा स्वाभाविक कर्म ज्ञानम् अतिक्रान्तुम् इच्छति इति एतद् दृष्ट्वा उपलभ्य ते किं कुर्वन्ति अत्येष्यन्ति अतिगमिष्यन्ति अस्मान् अतिगमिष्यन्ति इति अजानन् ते देवाः इत्येवं विज्ञाय भाष्यमनन्तरवाक्यम् इत्येवं विज्ञाय तम उद्गातारम अभिद्रुत्य तम उद्गातारम तम अंद्रे उद्गातारम मंत्रे किमस्ति तम अभिद्रुत्य तम उद्गातारम अभिद्रुत्य द्रावति श्री द्रू द्रावति मीन्स रनिंग धावति रनिंग इति द्रावति सो अभिद्रुत्य इत्युक्ते आभिमुख्येन धावित्वा इत्यर्थः अभिद्रुत्य इत्युक्ते आभिमुख्येन अभिमुखं गत्वा अतएव अभिगम्य इति भाष्यकारैरर्थः उक्तः तम उद्गातारम अभिद्रुत्य अंद्रे अभिगम्य तम उद्गातारम अभिद्रुत्य पाप्मना अविध्यन् अल्लवे पाप्मना अविध्यन् तस्य भाष्यं पठामि स्वेन असंगलक्षणेन पाप्मना तेन असंग इदिया आसंग इदिया आसंग इरबेकु इल्ली असंग तप्पिदे आसंग लक्षणेन आ दीर्घ इरबेकु मम पुस्तके दोषो अस्ति सो पाप्मना ते अविद्यन् अविद्यन् इत्युक्ते ताडितवन्तः ताडनं कृतवन्तः वेदनम् इति ताडनमप्युच्यते वेदनं चुच्चुवदु अथवा बीटिंग ताडनमप्यपि भवति वेदनम् इत्युक्ते तेलुगुनल्ली तेलुगु भाषायाम् उच्यते वेधिस्तुन्नाडु अंटे पर्सेक्यूटिंग मी कन्नडदल्लि इदो इल्लवो गोत्तिल्ल तेलुगुन अब्बा ಎಂತ ವೇದಿಸ್ತುನ್ನಾಡು ಆ ವೇದನ ಇದೆಯಾ ದಟ್ ಈಸ್ ಪರ್ಸಿಕ್ಯೂಟಿಂಗ್ ವೇದನ ಅದು ಅದೇ ಸೇಮ್ ಸೇಮ್ ಅರ್ಥಃ ಸೊ ಅತ್ರ ಪಾಪ್ಮನ ಇತಿ ಪಾಪ್ಮನ ತಾಡಿತವಂತಹ ಅಂದ್ರೆ ಪಾಪೇನ ಸಂಯೋಜನಂ ಕೃತವಂತಹ ಇತ್ಯರ್ಥಃ
यथा बाणेन ताड्यते चेत् बाणं गत्वा तत् तेन तद् विद्धं बाणेन विद्धः इत्युच्यते बाणविद्धः बाणः वेदनं करोति वेदनेन किं गच्छति तेन तत्र गत्वा तत्रैव तिष्ठति विद्धः तिष्ठति एवं किल विद्धः तिष्ठति तस्मिन् लग्नः तिष्ठति तस्मिन् रूढः तिष्ठति एवमत्र पाप्मना अयोजयन् अत पाप एव उच्यते स्वेन आसंगलक्षणेन पाप्मना सी पाप्मना शब्दम् उक्त्वा तस्य अर्थः अनन्तरं वक्तव्यमासीत् कदाचित् भाष्यकारः अर्थं पूर्वमुक्त अनन्तरं मन्त्रपदम् आनयन्ति सी स्वेन आसंगलक्षणेन पाप्मना पाप्मना इति मूलमन्त्रस्थपदम् उपादाय तस्य अर्थः स्वशब्दैर्वक्तव्यमासीत् किन्तु तस्य अर्थं पूर्वमेव ब्रूते भाष्यकारः स्वेन आसंगलक्षणेन पाप्मना असुरः केन पापेन संयोजितवन्तः आसक्तिरूपपापेन अविद्यन् इत्युक्ते ताडितवन्तः संयोजितवन्तः इत्यर्थः अत्र पापेन संयोजनम् इत्युक्ते आदौ तस्य स्वार्थेन यत् करोति स्वार्थबुद्धौ आसक्तिरस्ति ई स्वार्थबुद्ध्या यदि कर्म करोति आसक्तिर्जायते स्वार्थबुद्धिः आसक्त्योर्भेदो नास्ति विशेषतया स्वार्थः बुद्धिः आसक्तिस्तु ಒಂದು अटैच्मेंट मनोभावः अतएव आसक्तिना इत्युक्ते पापेन समयोजयन् ओके स पाप्मा का कुत्र अस्ति पापं कुत्र अस्ति अनन्तरवाक्ये उच्यते भाष्य मन्त्रं पठामि स यः स पाप्मा यदे वेदमप्रतिरूपं वदति स यः स पाप्मा इति द्विः मन्त्रे उक्तमस्ति सी विद्वान् स यः स पाप्मा यदे वेदमप्रतिरूपं वदति स एव स पाप्मा इति सो पापं किं तत् पापम् अत्रुच्यते स यः स पाप्मा प्रजापतेः पूर्वजन्मावस्थस्य वाचि क्षिप्तः स एव प्रत्यक्षीक्रियते सः यः पाप्मा आसीत् स एव इति अंद्रे यत् पापमस्ति तदेव पापम् इति उच्यते तत् प्रजापतेः पूर्वजन्मावस्थस्य वाचि प्रजापतेः पूर्वजन्मनि वागिन्द्रिये आसीत् क्षिप्तः प्रक्षिप्तः आसीत् स एष प्रत्यक्षीक्रियते इत्युक्ते प्रत्यक्षवत् सः शब्देन ब्रूते सः इत्युक्ते प्रत्यक्षवदुक्ते ब्रूते अतएव तत्र प्रत्यक्षीक्रियते इति पूर्वजन्मनि यत् पापम् आचरितं तत् पापं मनसि अनुषङ्गः नो सक्तमासीत् असक्तम् इत्युक्ते लग्नमासीत् युक्तमासीत् तदत्र प्रस्तौति प्रत्यक्षीक्रियते कोऽसौ यदे वेदमप्रतिरूपम् अननुरूपं यदे वेदम् अप्रतिरूपम् इत्युक्ते अननुरूपम् इत्युक्ते शास्त्रप्रतिषिद्धं तदेव इंद्रियेषु शास्त्रप्रतिषिद्धं स्वाभाविकं शास्त्रप्रतिषिद्धः स्वाभाविकः यो दोषो अस्ति स एव दोषः प्रतिषिद्धं वदति शास्त्रेण प्रतिषिद्धं सत्यं प्रियं हितं च ब्रूयात् शास्त्रेण किमुच्यते सत्यं ब्रूयात् हितं ब्रूयात् प्रियं ब्रूयात् यो असत्यं ब्रूते अप्रियं ब्रूते अश्लीलादिकं वर्णयति निन्दां करोति अश्लीलं ब्रूते असत्यं ब्रूते अहितं ब्रूते अनर्थकरं ब्रूते एतत्तु पापनिमित्तमेव सर्वेषु इन्द्रियेषु द्विविधरूपाणि कर्माणि सन्ति ज्ञानं च ज्ञानमित्युक्ते बुद्धिरपि ज्ञानम् उत्तमबुद्धिः नीचबुद्धिः उत्तमबुद्धिः शास्त्रनिमित्तं
अधमबुद्धिः स्वाभाविकदोषनिमित्तम् अत्र शास्त्रप्रतिषिद्धं वदति वाचा यत् शास्त्रप्रतिषिद्धं वदति येन प्रयुक्तः असभ्य बीभत्स अनृतादि अनिच्छन्नपि वदति अत्र पश्य येन प्रयुक्तः इत्युक्ते तत् पापेन प्रयुक्तः आसंगरूपपापेन संयुक्ता अभूत वागिन्द्रियं पापेन संयोजिता अभूत अतः तत् वाक् किं करोति शास्त्रनिषिद्धं ब्रूते शास्त्रनिषिद्धं किं येन प्रयुक्तः इत्युक्ते तेन पापेन प्रेरितः प्रयुक्तः इति प्रेरितः तेन पापेन प्रेरितः असभ्यं भूते असभ्यं मीन्स् अश्लीलं बीभत्सम् इत्युक्ते सम् कैण्ड् आफ् ए हार्श शब्दं बीभत्समिति ಸ್ವಾಮೀಜಿ ಏನಾದರೂ ಹೇಳಿದ್ದಾರೆ ಇದಕ್ಕೆ ಕನ್ನಡ ಭಾಷಾಯ ಎಲ್ಲಿದೆ ಯಾವುದು ಎಲ್ಲಿದೆ ಅಪ್ಪ ಪೇಜ್ ನಂಬರ್ 60 ಭಾಷ್ಯ ಭಾಗದಲ್ಲಿ ಲೌಕಿಕ ಜ್ಞಾನ ಕರ್ಮಗಳು ಅಲ್ಲಪ್ಪ ನಿನ್ನ ಪೇಜ್ ನಂಬರ್ ಬೇರೆ ಇದೆ ಅನಿಸುತ್ತದೆ 101ನಲ್ಲಿ ಸಭೆಯಲ್ಲಿ ಆಡಬಾರದ ಬಂಡ ಮಾತು ಮುಂತಾದದ್ದು ಅಸಭ್ಯ ಐ ಥಿಂಕ್ ಆನಂದಗಿರಿನಾಪಿ ಉಕ್ತಂ ಭವೇತ್ ಆನಂದಗಿರಿ ಅಲ್ಲೆಲ್ಲೋ ಇಟ್ಟಿದ್ದೀನಪ್ಪ ಓಕೆ ತೋ ಅಸಭ್ಯಂ ದೆನ್ ಇನ್ನೊಂದೇನು ಬೀಭತ್ಸಂ ಅಂದರೆ ಶವ ರಕ್ತ ಕೀವು ಇವುಗಳ ವರ್ಣನೆಯೇ ಮುಂತಾದದ್ದು ಬೀಭತ್ಸ ಅಂದರೆ ಅಗ್ಲಿ ಡರ್ಟಿ ಪದಾರ್ಥ ಚಿಂತನಂ ಬೀಭತ್ಸಂ అంటే మనసి బీభత్సం జనయతి అంటే అల్లోల కల్లోలం డిస్టర్బ్ కరోతి మనః వ్యాకులం కరోతి బీభత్సం జనయతి అంటే జుగుప్సాం జనయతి అసభ్యపదేన మనసి పీడా జాయతే వేదనం జాయతే బీభత్సపదేన జుగుప్సా జాయతే భేదः అవగतः बीभत्सपदेन जुगुप्सा जायते अनन्तरं किं च शब्दः असभ्य बीभत्स अनृतं तु सर्वेपि जानन्ति ಅಂದರೆ यद्दृष्टं यद् यथा दृष्टं तथैव ब्रूते यथा दृष्टं यथा श्रुतं ब्रूते सत्यं किन्तु दृष्टात् अन्यत् श्रुतात् अन्यत् दृष्टात् अन्यत् श्रुतात् अन्यत् पठितात् अन्यत् दृष्टात् श्रुतात् पठितात् अन्यत् ब्रूते असत्यं ಓ ಹಾಗೆ ಹೇಳಿದಾರ ನೆನಪಿಲ್ಲ ಆನಂದಗಿರಿ ಇದ್ದರೆ ಹೇಳು ಓದು ಅಸಭ್ಯ ಪದಸ್ಯ ಅರ್ಥಂ ಬ್ರೂಹಿ ಪಠ ಒಂದು ನಿಮಿಷಪ್ಪ ನಾನು ಓಪನ್ ಮಾಡ್ತೀನಿ ಇವಾಗ ಸಿಕ್ಕಿದೆ ಅಲ್ಲಿದೆ ಯಾರಿದೆ ಕೈಲಾಸಾಶ್ರಮನ 66ನಲ್ಲಿ 66 ಏನಾ 97 90 ಅದಪ್ಪ ಮುಂದೆ ಇರಬೇಕು ಅದೇ ಹೇಳ್ಕೊಳ್ಳಿ 98 99 ಕರೆಕ್ಟ್ ಹತ್ರ ಥರ್ಡ್ ಲೈನಾ ಅಸಭ್ಯಂ ಇದೆಲ್ಲ ನಾವು ಟೀಕಾ ಅಂದರೆ ಇದೇ ಸೇರಿಸ್ಕೊಂಡ್ರೆ ಆಗಿಬಿಡ್ತದೆ ಇನ್ನೇನು ಸ್ವಾಮೀಜಿ ಕನ್ನಡ ಭಾಷಾಯಾಂ ಲಿಖಂತಿ ಇತಿ ತತ್ರ ಅನೂದ್ಯ ಕನ್ನಡ ಭಾಷಾಯಾಂ ಲಿಖಂತಿ किन्तु अस्माभिः आनन्दगिरिवाक्यान्येव उदाहर्तव्यानि यथा तथं यथावत् ಒಂದು ನಿಮಿಷ असभ्यम् अहम् अधोरेखया अङ्कयामि अंडर्लैन् करोमि इति असभ्यमिति सभानर्हं स्त्रीवर्णनादि न केवलं स्त्री यत्किमपि सभायाः अयुक्तम् इति अनर्हं बीभत्सम् इत्युक्ते भयानकं प्रेतादिवर्णनम्
स्वामिभिः किमपि अन्यत् उक्तं जुगुप्साकरमित्युक्तम् अत्र तु प्रेतादिवर्णनं भयानकं किन्तु अनृतम् अयथादृष्टवचनम् एवम् आदिशब्दात् पिशुनत्वं गृह्यते पैशुन्यं जानासि सत्यं परोक्षे तस्य निन्दनं परोक्षे निन्दनं पैशुन्यमुच्यते అంటే పరరంధ్ర परस्मै परस्य रंध्र प्रकटनम अन्यस्य दोष आख्यानम अन्य समक्षम अन्यस्य पुरतः अन्यस्य दोष आख्यानम पैशुन्यम उच्यते अल्लवे परस्मै पररंध्र प्रकटनम इति भाष्यकारैः कुत्रचित् गीताभाष्ये उक्तमिति भाति परस्मै पररंध्र रंध्रमित्युक्ते दोषः परस्मै परदोष प्रकटनं पैशुन्यमुच्यते ओके किमत्र प्रजापतेर्वाचि पाप्मसत्वे मानमुक्तं भवति इत्याशंक्य स एव स पाप्मा एतत् आनन्दगिरि टीकायां पूर्वं पठितव्यमासीत् अपठितत्वात् एवं स्पष्टं नास्ति अस्तु नन्नದು ಎಲ್ಲದೂ ಪ್ರಾಬ್ಲಮ್ ಇದೆ ಮೂಲ ಭಾಷ್ಯನೂ ಇಲ್ಲ ಮೂಲ ಭಾಷ್ಯ ಒಳ್ಳೆಯ ರೀಡಿಂಗ್ ಇಲ್ಲ ಅಲ್ಲವೇ ಅದು ಕನ್ನಡ ಓದಬೇಕು ಸ್ವಾಮೀಜಿ ರೀಡಿಂಗ್ಗೋಸ್ಕರ ಕನ್ನಡ ಪುಸ್ತಕ ನನಗೆ ತುಂಬ ಕಷ್ಟ ಕನ್ನಡಿಗರು ಓದ್ಕೊಂಡು ಬಿಡ್ತಾರೆ ನೇರಾಗಿ ಸೊ ಅಸಭ್ಯ ಬೀಭತ್ಸ ಅನೃತಾದಿ ಅನಿಚ್ಛನ್ನಪಿ ವದತಿ ಅನಿಚ್ಛನ್ನಪಿ ಇತ್ಯುಕ್ತೆ ಕೋ ಅರ್ಥಃ अनिच्छन्नपि वदति इत्युक्ते को अर्थः जानासि भाष्यकारैरुक्तम् इति अनिच्छन्नपि वदति अनेन आनन्दगिरिटीकायां किमपि नोक्तं किन्तु अत्र कैलासाश्रमे चतुर्थटिप्पणे पापरूप शरेण अनिच्छन् नो अल्लप्प इल्ल वदति येन प्रयुक्तः नन्ते येन प्रयुक्तः येन इति येन अदृष्टरूपेण पाप्मना प्रेरितः तथा च अदृष्टमेवात्र पाप्मशब्दितमिति सूचितमिति भवति अंदे पापं प्रत्यक्षं न भवति अदृष्टरूपेण भवति येन प्रयुक्तो असभ्य बीभत्स अनृतादि अनिच्छन्नपि भूते अनिच्छन् इत्युक्ते असंकल्पितमिति उक्तं किम् आनन्दगिरि वा अन्येन वा केनचित् अनिच्छन्नपि इत्युक्ते असंकल्पितम् अंदरे जानन् अब्रूते आवेशेन ब्रूते इंपल्स अल्लवे कोपेन वा आवेशेन वा अनिच्छन्नपि तद् मुखेन आयाति यस्य संस्कारः शुद्ध संस्कारो अस्ति कोपकालेपि अशिष्ट शब्दाः नायान्ति कोपकालेपि असभ्य शब्दाः अशिष्ट शब्दाः नायान्ति कोपकालेनापि किन्तु यस्य संस्कारः तादृशः अस्ति सामान्यकाले नायाति कोपकाले आयाति तद् अनिच्छन् इत्येतत् अनिच्छन् इत्युक्ते असंकल्पितम् आवेशकाले कोपादि आवेशमग्ने आवेशरतः तत् स्वयमेव आयाति तत् अदृष्टम् इत्युक्ते पूर्वपापनिमित्तं तथा आयाति एवं ओके अनेन कार्येण अप्रतिरूपवदनेन अननुरूपवदनेन किं भवति अनेन कार्यम् अननुरूपवदनरूपकार्येण अनुगम्यमानः अनुगच्छति प्रजापतेः कार्यभूतासु प्रजासु वाचि वर्तते प्रजापतेः कार्यभूताः देवाः प्रजापति इत्युक्ते तत् किमुच्यते ऐतरेय भाष्ये उक्तं विराट् रूपस्य अवयवाः एव देवाः विराट् आदौ पिण्डाकारेण भवति पिण्डाकारानन्तरं समष्टि आकारवान् विराट् भवति तस्य अवयवाः एव देवाः अत एव प्रजापतौ विद्यमानपापं देवेषु अपि आयाति अनेन कार्येण अप्रतिरूपवदनेन अनुगम्यमानः प्रजापत्यासु प्रजासु
प्रजाः सर्वेपि प्रजापतिपुत्राः एव। प्रतिपन्नेन असत्यवदनादिना लिंगेन तद्वाचि पाप्मा अनुमीयते आनंदगिरिभूते। प्रजाः के? प्रजाः प्रजापतेः पुत्राः प्राजापत्याः। देवेषु किं भवति? प्रजापतौ विद्यमान पापं प्रजापतिपुत्रेषु अपि दृश्यते। प्रतिपन्नेन असत्यवदनादिना लिंगेन तद्वाचि पाप्मा अनुमीयते। इद अनुमानं दर्शयते। अब्बा इद अनुमान प्रमाण। विमतं पाप्म, दिस् इज नैयायिक स्टैल। विमतं पाप्मपूर्वकं प्रतिकूलधी विषयत्वात् दुःखवत्यः यस्य पाप्मा प्रजावाच्यनवितः स एव प्रजापतिवाचि पाप्मानं गमयति। विमतं कारणपूर्वकं कार्यत्वात् घटवतो न च प्रजापतिं दुरितं प्राजापत्यं तद्विना हेत्वन्तरादेव स्यात्। करणानुविधायित्वात् कार्यस्य न च तत्कारणेऽपि परस्मिन् प्रसंगः अपापविद्धम् इति श्रुतेः। ಕೆಲವು ಒಳ್ಳೆಯ ಮಾತುಗಳೇ ಹೇಳ್ತಾ ಇದ್ದಾರೆ. ಇದೆಲ್ಲ ಮುಂದೆ ನೋಡಬೇಕಪ್ಪ. ಕಾರಣಪೂರ್ವಕಂ ಕಾರ್ಯತ್ವಾತ್ ಘಟವತ್. ಇಲ್ಲಿ ಏನು ಹೇಳ್ತಾರಂದರೆ 16 अनुमीयते। कारणमिहोपादानं विवक्षितं न च प्रजागतम् इत्यादि। यत् प्रजागतं दुरितं प्राजापत्यं तदेव प्रजापतिनिष्ठम् इत्यर्थः। तच्च विना हेत्वन्तरादेव स्यादिति न च वाच्यं। कारणानुविधायित्वात् कार्यस्य कारणपूर्वकत्वात् इति साध्याहारं योजयन्ति। एकस्यैव दुरितस्य कारणस्थदुरितत्वेन कारणत्वं कार्यस्थदुरितत्वेन च कार्यत्वमिति भावः। ओहो हागा। कारणपूर्वकं कार्यत्वात् घटवत् न च प्रजागतं दुरितं प्राजापत्यं तद्विना हेत्वन्तरादेव स्यात्। कारणानुविधायित्वात् कार्य प्रजासु विद्यमानं पापं प्रजापतौ न भवति। ಅಂದರೆ कार्ये विद्यमानं पापं कारणे न भवति। कारणं न गच्छति। कारणे विद्यमानं पापं कार्ये आयाति। कार्यगतदोषं कारणं नानुगच्छति। कारणगतः दोषः कार्ये आयाति। न च तत् कारणेऽपि परस्मिन्। वस्तुतः कारणेऽपि स दोषो नास्ति इत्युच्यते। पाप्मप्रसक्तिरित्यर्थः। अपापविद्धं न च न वै देवान् पापं गच्छति। ओके इति श्रुतेर् न सूत्रेऽपि पापवेदस्तस्य फलावस्थास्य अपापत्वेऽपि यजमानावस्थस्य तद्भावात्। इति ಚೆನ್ನಾಗಿದೆ ಪಾಯಿಂಟ್. ಆನಂದಗಿರಿಣ ಉಕ್ತಂ. ನನಗಿದೇ ಸಂದೇಹ ಬಂತು, ಈಗ ಬಂದಿದೆ. ಸಿ ಕಥಂ ಪ್ರಜಾಪತೌ ಪಾಪಂ ಭವತಿ? ಪ್ರಜಾಪತಿ ನಾಮ ಹಿರಣ್ಯಗರ್ಭಃ. ಹಿರಣ್ಯಗರ್ಭಸ್ಥು ಸಗುಣಬ್ರಹ್ಮ, ಸಗುಣಬ್ರಹ್ಮಸ್ತು ನಿತ್ಯಶುದ್ಧಃ. ಅತ್ರ ಪಠ ನ ಚ ತತ್ कारणे अपि पापं वस्तुतः नास्ति। आनंदगिरि ब्रूते परस्मिन् प्रसंगः तत् पापप्रसंगः कारणे अपि पापप्रसंगो वस्तुतः नास्ति। कुतः? अपापविद्धम् इति मन्त्रः ब्रूते। अपापविद्धम् इत्युक्ते पापेन असंसृष्टं, विद्धम् इत्युक्ते संसृष्टं, सम्बद्धं, पापेन असंसृष्टमिति। न च नह वै देवान् पापं गच्छति। श्रुति अन्यापि श्रुतिर्भूते देवेषु अपि पापं नास्ति। न च नह वै देवान् पापं गच्छति इति श्रुतेर्न सूत्रेऽपि पापवेदः। अष्टमे बृहदारण्यकं। न च नह वै देवान् पापं गच्छति इति श्रुतेः न सूत्रेऽपि पापवेदः तस्य फलावस्थस्य अपापत्वेऽपि। अतएव सूत्रमित्युक्ते हिरण्यगर्भः। जानासि? सूत्रमित्युक्ते न च नह वै देवान् पापं गच्छति, देवान् पापं न गच्छति इति श्रुतिवाक्यम्। इति श्रुतेः आनन्दगिरिवीटिकां पठामि। इति श्रुतेरनुसारेण न सूत्रेऽपि पापवेदः पापसंसर्गः। सूत्रे अपि हिरण्यगर्भे अपि पापसंसर्गो नास्ति। तस्य फलावस्थस्य हिरण्यगर्भस्य फलरूपं किं? फलावस्था देवादयः।
फलावस्थस्य अपापत्वेऽपि अत एव हिरण्यगर्भे यत् पापं नासीत् तत् देवेषु कथम् आयाति? देवेषु अपि पापं वस्तुतः नास्ति। सी तस्य फलावस्थस्य अपापत्वेऽपि फलावस्थस्य देवस्य अपि यजमानवस्थस्य तद्भावादिति अत्र पश्य। सी हिरण्यगर्भे पापं नास्ति, शुद्धः एव। देवाः अपि हिरण्यगर्भस्य अंशभूताः, अवयवभूताः, तेषु अपि पापं नास्ति। कुतः? देवाः परमात्मनः एव अवयवभूताः, सगुणब्रह्मणः। देवः यथा शुद्धः, देवाः अपि तथैव शुद्धाः भवन्ति। तर्हि शुद्धेषु देवेषु पापसंसर्गः कथम् आयातम् इत्युक्ते, ते देवाः यदा मनुष्यजीवरूपे यजमाने मनुष्ये इन्द्रियरूपेण यदा तिष्ठन्ति, तत्र तज्जीवेन तत्तत् मनुष्यैः कृतपापवशात् तत् इन्द्रिये यावत् कालं स देवता इन्द्रियरूपेण तिष्ठति तावन्तं कालं तत्र पापसंसृष्टो भवति। मम इन्द्रियं, मम चक्षुरिन्द्रियं पापसंसृष्टं भवति, उभयविधं भवति। यावत् इन्द्रियं मम इति भावयामि, यावदिन्द्रियं मम इति मन्ये, तत्र अहमिति अभिमानो अस्ति इति तत् मया कृतं पापं मम इन्द्रिये संसृष्टं भवति। किन्तु इन्द्रियं तु स्वयं देवतारूपत्वात् स्वयं देवतारूपः शुद्ध एव। किन्तु जीवे यदा तिष्ठति तत् जीवगतपापवशात् स एव देवः अशुद्धो भवति। ಇದು ಆನಂದಗಿರಿ ಮೋರ್ ಕ್ಲಾರಿಫಿಕೇಶನ್ ಕೊಟ್ಟರಲ್ಲ. ಅದೇ ನಾನು ಹೇಳಿದ್ದೀನಿ, ಟೀಕಾಗಳಲ್ಲಿ ಕೆಲವು ವಿಷಯಗಳು ಚೆನ್ನಾಗಿರುತ್ತವೆ, ಕೆಲವು ಮೂಲವಿದ್ಯಾ ಅಂತಾದಿಗಳು ಅಂಥದ್ದು ಬಿಡಬಹುದು, ಬಟ್ ಎಷ್ಟೋ ವಿಷಯಗಳು ಚೆನ್ನಾಗಿ ಹೇಳ್ತಾರೆ. ಇದು ಚೆನ್ನಾಗಿಲ್ಲವ ಪಾಯಿಂಟ್. ಸೊ ಪಾಪತ್ವೇಪಿ ಯಜಮಾನ ಅವಸ್ಥಸ್ಯ ತದ್ಭಾವಾತ್. ಆನಂದಗಿರಿ ಟೀಕಾ, ಯಾಕಂದರೆ ಟೀಕಾ ಓದಿ ಹೇಳಿದ್ದರೆ ಯು ವಿಲ್ ಬಿಕಮ್ ಫೆಮಿಲಿಯರ್ ವಿತ್ ಆನಂದಗಿರಿ ಲ್ಯಾಂಗ್ವೇಜ್. ಸ್ವಲ್ಪ ಟಫ್ ಇರುತ್ತದೆ. ಕೆಲವು ಪೇಜಸ್ ಕೇಳಿದ್ದರೆ ದೆನ್ ಯು ವಿಲ್ ನೋ ಹೌ ಟು ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್ ಆನಂದಗಿರಿ ಟೀಕಾ. ಯು ಹ್ಯಾವ್ ಟು ರೀಡ್ ಡಿಫ್ರೆಂಟ್ ಆಥರ್ಸ್. ವಿವಿಧ ಲೇಖಕಾನಾಂ ಗ್ರಂಥಾನ್ ಪಠತಿ ಚೇತ್ ವಿವಿಧ ಲೇಖಕಾನಾಂ ಪದಜಾಲಂ, ದೇರ್ ವೊಕ್ಯಾಬ್ಯುಲರಿ, ದೇರ್ ಸ್ಟೈಲ್ ವಿದಿತೋ ಭವತಿ. नो चेत् केवलं भाष्यपठनेन किं भवति, भाष्यमात्रम् अवगन्तुं शक्यते, नूतनग्रन्थः पठितुम् अवगन्तुं न शक्यते. अत एव विविधव्याख्यानानि पठितव्यानि. अत्र पश्य, न च नः वै देवान् पापं गच्छति इति श्रुतेः श्रुत्यनुगुण्येन न सूत्रेऽपि पापवेदः, तत्र कामः अपेक्षितं। तस्य फलावस्थस्य अपापत्वेऽपि यजमान अवस्थस्य तद्भावात्। यजमाने अवस्थितस्य, कस्य? देवानां। यजमाने अवस्थितस्य देवस्य तद्भावात् इत्युक्ते पापसद्भावात्। तद्भावः पापसद्भावः। आद्यसकाराभ्यां कारणस्थं पाप्मानमनूद्य तस्यैव कार्यस्तत्वमुच्यते, उत्तराभ्यां तु कार्यस्थं पाप्मानमनूद्य तस्यैव कारणावस्थमिति विभागः। अस्तु, एतत्तु पुनरपि अहं पठित्वा वक्ष्यामि श्वः. अद्य तु अल्लवे इदु बेसिक् पायिण्ट् ಹೇಳಿಬಿಡೋಣ, ಮುಂದುವರಿಯೋಣ ಅಲ್ಲವೇ. ಸೊ ಇತಿ ಪಾಪಸ అంటే ಪಾಪೇನ ಸಂಸರ್ಗೋ ಅಭೂತ್. ಪಾಪಸಂಸರ್ಗಂ ಅಧಿಕೃತ್ಯ ಇತೋಪಿ ಕಿಂಚಿತ್ ವಕ್ಷ್ಯಾಮಿ, ಶ್ವೋ ವಕ್ಷ್ಯಾಮಿ. ಕಾರ್ಯಭೂತಾಸು ಪ್ರಜಾಸು ವಾಚಿ ವರ್ತತೆ ಸ ಏವ ಅಪ್ರತಿರೂಪವದನೇನ ಅನುಮಿತಃ. ಸಿ ಅಪ್ರತಿರೂಪಂ ವದತೀತಿ ಅನೇನ ಅನುಮೀಯತೆ ತತ್ರ ಪಾಪಸತ್ವಂ. ಅನನುಗುಣಂ ಬೀಭತ್ಸಾದಿಕಂ ಅನೃತಾದಿಕಂ ಯದಿ ಬ್ರೂತೆ ತತ್ರ ಪಾಪಸಂಸರ್ಗೋ ಅಸ್ತಿ ಇತಿ ಅನುಮಾತುಂ ಶಕ್ಯತೆ. ಸ ಪ್ರಜಾಪತಿರ್ವಾಚಿ ಗತಃ ಪಾಪ್ಮ ಕಾರಣಾನುವಿದಾಯಿ ಕಾರ್ಯಂ. ಸೊ ಪ್ರಜಾಪತೌ ಅಸ್ತಿ ಇತಿ ಬ್ರೂತೆ, ಆನಂದಗಿರಿರ್ಭೂತೆ ಪ್ರಜಾಪತೌ ನ ವರ್ತತೆ ದೇವೇ ಏವ ವರ್ತತೆ ಇತಿ. ದೇವೇ ಅಪಿ ನ ವರ್ತತೆ ಯಜಮಾನೇ ಏವ ವರ್ತತೆ ಇತಿ, ಅಲ್ಲವೇ? ಇದನ್ನು ಸ್ವಲ್ಪ ಯೋಚನೆ ಮಾಡಬೇಕು. ಯೋಚನೆ ಮಾಡಿ ಪುನಃ ಶ್ವೋ ವಕ್ಷ್ಯಾಮಿ. ಬಟ್ ಅನೇನ ದ್ವಿತೀಯ ಮಂತ್ರ ಸಮಾಪ್ತಿ ಮೇಷ್ಯತಿ. ಕಿಂಚಿತ್ ವಿಚಾರ್ಯ ಇಕ ತೃತೀಯ ಚತುರ್ಥ ಪಂಚಮ ಷಷ್ಠೇಷು ಷಷ್ಠ ಸಪ್ತಮ ಪರ್ಯಂತಂ ತತ್ರ ಭಾಷ್ಯನ್ನಾಸ್ತಿ ವಿಶೇಷತೆಯ. ಏಕೆಂದರೆ ಎಲ್ಲವೂ ರಿಪಿಟೇಷನೇ. ಏಕೈಕ ಇಂದ್ರಿಯಂ ಅಧಿಕೃತ್ಯ ಬ್ರೂತೆ.
वाकनन्तरं प्राणः, अनन्तरं चक्षुः, अनन्तरं श्रोत्रम्, अनन्तरं किमुच्यते मनः। एवम् एकैकम् इन्द्रियं गृहीत्वा तदेव द्वितीयमन्त्रे यदुक्तं तदेव अनुवर्तते, तदेव ब्रूते। अत एव तत्र विशेषो नास्ति। तथापि किञ्चित् पठित्वा वक्ष्यामि, श्वः वक्ष्यामि। अस्तु, समय आयता? ಆಯಿತು ಅಂದರೆ ಐ ಥಿಂಕ್ 8:15 to 9 ಮುಗಿಸೋಣ. ಐ ಥಿಂಕ್ 5 minutes ಇದೆ ಇವತ್ತು, ಅಲ್ಲವೇ? ತಥಾಪಿ ಅಷ್ಟು ಇವತ್ತು ಮುಗಿಸೋಣ, ನಾಳೆನೇ ಹೇಳ್ತೀನಿ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.